రాధేకృష్ణ. ఓం శ్రీ గురుభ్యో నమః. శ్రీమన్నారాయణీయం దశకం నంబర్ 20 ऋषभदेव चरित्रम. ट्यून मोक्षार्थ. प्रियव्रतस्य प्रियपुत्रभूताः आग्नेत्रराजा तुदितो हि नाभिः त्वां दृष्टवान् इष्टतमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अपिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुतमर्त्यमाणः स्वयं जनिष्येऽहमिति ब्रुवानः तिरोदता बर्हिषि विश्वमूर्ते नाभिप्रियायामतमेरुदेव्यां त्वमंशधो भूरुषभापितानः आलोकसामान्यगुणप्रभाव प्रभाविता शेषजनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निदाय नाभिसह मेरुदेव्यां तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदं ते इन्द्रस्त्वतुत्कर्षकृधातमर्षात् ववर्षनास्मिन्नजनाभवर्षे यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेन व्यददा सुवर्षम् जितेन्द्रदत्तां कमणीं जयन्तीम् अदोद्वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतं तनूजान् येषां क्षितीशो परदोग्रजन्मा न वा भवन् योगिवरा न वान्ये त्वपालयन् भारतवर्षकण्ठान् सैकात्वशीतिस्तव शेषपुत्राः तपोबलाद् भूसुरभूयमीयुः उक्त्वा सुदेभ्योत मुनीन्द्रमध्ये विरक्तिभक्त्यान्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्य वृत्तिम् अदाझडोन्मत्तपिशाचचर्यां परात्मुभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमाणः विकारहीनो विचचार कृत्स्नां महीमहीनात्मरसाभिलीनः शयुव्रतं को मृगकाकचर्यां चिरं चरन्नाप्यपरं स्वरूपं दवाहृताङ्गः कुटकाचले त्वं तापान् ममापाकुरु वातनाथ. श्रीहरये नमः. श्रीहरये नमः. श्रीहरये नमः. सर्वत्र गोविन्दनाम संकीर्तनं. गोविन्द गोविन्द. राधेकृष्ण.